वेस्टर्न् ओडिसा पश्चिमप्रान्ते विद्यमानानां जनानां कृते एकं सौभाग्यस्य विषयः वर्तते। आश्चर्यजनकः भवन्ति। केरलप्रदेशे नुआखाई पर्व किमस्ति? भूमिर्यस्मात् कृषिफलयुता पाल्यते पर्वतस्मात् क्षेत्रे गिर्ना कुलपरिचिता अभीष्टदेवी च तोषात्। तर्हि श्लोकस्य गमनात् पूर्वं धन्यवादः ददामि सः महोदयः ये तस्य श्लोकस्य रचनां कृतवान्। नमस्ते। कथं सन्ति सर्वे? सम्यक् सन्ति इति मन्ये। फैनल् टीचिङ्ग् श्वः अस्ति मम। इदानीम् अहं वीडियो करोमि। किमर्थमित्युक्ते श्वः आगमनात् परं मोडेल् तत्र समर्पितं भवति। तर्हि अहम् अद्य करोमि वीडियो कुर्वन् अस्मि 6/1/2025 दिनाङ्के। तर्हि सर्वे सम्यक् सन्ति इति मन्ये। वीडियो प्रथमे आरम्भः कुर्मः। ततः पूर्वं सर्वे अवश्यं चैनल मिस्टर् सम्यक् ब्लॉग्स सब्स्क्राइब कुर्वन्तु इति प्रार्थयामि। ततः परं गच्छामः। सर्वेषां परिसराणां फैनल् टीचिङ्ग् समाप्तं जातं, परन्तु गुरुवायूर् अद्य 6 दिनाङ्के 7 दिनाङ्के 8मदिनाङ्कपर्यन्तं फैनल् टीचिङ्ग् भविष्यति। श्वः मम अस्ति। सर्वे प्रथमे ओडिसा प्रदेशस्य वेस्टर्न् ओडिसा पश्चिमप्रान्ते विद्यमानानां जनानां कृते एकं सौभाग्यस्य विषयः वर्तते। किमर्थम् इत्युक्ते यत् मोडेल् अस्ति तत् मोडेल् प्रतिकृतिः किं भवति? वेस्टर्न् ओडिसा एक प्रसिद्धं पर्व अस्ति। तस्य स्वरूपं किं? तत् किमस्ति? पद्यमस्ति, गद्यमस्ति, किमस्ति? तत् अग्रे पश्यामः। तर्हि सर्वे निश्चयेन प्रार्थयामि सर्वे सब्स्क्राइब कुर्वन्तु। बहुविध वीडियो कंटेंट भिन्नप्रकाराः कंटेंट आगच्छति। तर्हि सर्वे सब्स्क्राइब कुर्वन्तु। तर्हि सर्वे पश्यन्तु, अवश्यं स्किम् मा करोतु, अवश्यं पश्यन्तु सर्वे किम् अस्ति मोडेल्। नुआखाई पर्व सर्वे आश्चर्यजनकः भवन्ति। केरलप्रदेशे नुआखाई पर्व किमस्ति? छात्राणाम् अवबोधनं स्तरः कीदृशं भवति? नुआखाई पर्व छात्राः न जानन्ति। तर्हि कथं पाठयामः? अग्रे पश्यन्तु। भारतदेशे बहूनि राज्यानि सन्ति। यथा केरलराज्ये किं भवति? केरलराज्ये ओणम् इति प्रसिद्धः पर्व वर्तते। ओणं मध्ये किं भवति? महाबलिः आगच्छति। तस्मिन् दिने सर्वे जनाः नूतनवस्त्राणि धारयन्ति, सद्यं खादन्ति। एवमेवं कृषिभित्तिकं पर्वं भवति तत्। किं रङ्गोली इत्यादिकमपि कुर्वन्ति। ततः परं कुर्वन्ति। तर्हि नुआखाई पर्व विषये किं जानन्ति? नुआखाई विषये किं जानन्ति? तर्हि श्लोकस्य गमनात् पूर्वं धन्यवादः ददामि सः महोदयः ये तस्य श्लोकस्य रचनां कृतवान्। तर्हि बहु सौभाग्यस्य विषयः वर्तते। अयं विषयः पश्चिम ओडिसा प्रदेशस्य
गौरवस्य विषयः वर्तते। सः महोदयः युवकविः धर्मराज वाक् महोदयः इदानीं महोदयः महिला विश्वविद्यालयः बलाङ्गीरि जनपदे पाठयन्ति, लेक्चर् सन्ति। बरगड जनपदे तेषां महोदयानां जन्म अभवत्। तर्हि बहु सौभाग्यस्य विषयः अस्ति। तर्हि विषये प्रविशामः। श्लोकं भवति। भूमिर्यस्मात् कुशिफलयुता पाल्यते पर्वतस्मात् क्षेत्रे गिर्ना कुलपरिचिता अभीष्टदेवी चतुषात् गेहे गेहे सरसमसजं नव्यपत्रे नवान्नं पूर्णं स्नेहि रनुजसकलं ज्येष्ठवृन्दं प्रणम्यम्। अस्तु, तर्हि तस्य अर्थः पश्यामः, जानीमः। अस्तु, किमस्ति? कुशीफलयुता। कदा पर्व? प्रथमे पङ्क्तिमध्ये कदा पर्व, नुआखाई पर्व कदा परिपाल्यते तस्य विषये अस्ति। भूमेः यदा कृषकः बीजारोपणं कुर्वति, पश्यन्तु अत्र पश्यन्तु, यदा कृषकः किं भवति? बीजारोपणं करोति। तद् बीजं यदा वृक्षं भवति, वृक्षे फलानि आगच्छन्ति, तदा अर्थात् भाद्रवमासस्य पञ्चमी तिथौ नुआखाई पर्वस्य पालनं भवति। अर्थात् नुआखाई पर्व परिपाल्यते भाद्रवमासे। सेकेण्ड्, द्वितीयपदे गच्छामः। क्षेत्रे गिर्ना कुलपरिचिता अभीष्टदेवी चतुषात्। अत्र पश्यन्तु, किञ्चित् बृहत् लघुमडल् अस्ति, परन्तु पद्य आधारेण प्रतिकृतिः अस्ति। लघु अस्ति, चिन्ता नास्ति। बृहत् भवति चेदपि न भवति। तर्हि किमस्ति? किञ्चित् तर्हि द्वितीयपङ्क्ति, क्षेत्रे गिर्ना, क्षेत्रे कृषिक्षेत्रे किं भवति? गिर्ना पूजिता, पूजार्चनां भवति। का देवी? अभीष्टदेवी। कीदृशी अभीष्टदेवी? कुलपरिचिता। कुलस्य सर्वे जनाः स्वीय आराध्यदेवी इष्टदेवी मां सम्बलेश्वरी। पश्चिम ओडिसा प्रान्ते सर्वेषां 15 जिल्लानाम् इष्टदेवी भवन्ति मां सम्बलेश्वरी, माता सम्बलेश्वरी। तस्य पूजार्चनां भवति। तस्मिन् दिने कृषिक्षेत्रे पूजार्चनां भवति। सन्तोषेण पूजार्चनां कुर्वन्ति सर्वे जनाः। ततः परं तृतीयपदे किमस्ति? तृतीयपादे गेहे गेहे सरसमसनं नव्यपत्रे नवान्नम्। क्षेत्रे गेहे इत्युक्ते गृहं। गृहे किं भवति? सरसमसनं नव्यपत्रे नवान्नम्। अर्थात् नव्यपत्रे सरसमसनं
असममित्युक्ते भोजनं भोजनपदार्थानि सरसं रसयुक्तं भोजनं नवान्नं प्रतिगृहे सरसयुक्तं भोजनम् अन्नं नव्यपत्रे भवति। सर्वे जानन्ति नव्यपत्रे नूतनं पर्णं मध्ये पत्राणि स्वीकृत्य तस्य पात्राणि निर्माणं कुर्वन्ति। तत्र रसयुक्तं भोजनं व्यजनं नवान्नं भोजनं कुर्वन्ति, भक्षणं कुर्वन्ति सर्वे। ततः परं नेक्स्ट् चतुर्थपादे किमस्ति? पूर्णं स्नेही ऋणुजसकलं ज्येष्ठवृन्दं प्रणम्यम्। अर्थात पूर्णं स्नेही अनुजसकलं सर्वे किं कुर्वन्ति? अनुजः कनिष्ठानां कृते सस्नेहभावं प्रदर्शयन्ति, आलिङ्गनं कुर्वन्ति। ततः परं ज्येष्ठानां कृते प्रणामं कुर्वन्ति। पश्यन्तु अत्र ज्येष्ठानां प्रणामं कुर्वन्ति। अत्र पश्यन्तु सर्वे मूर्ति अस्ति तत् नमस्कारं कुर्वन्ति। सर्वे अत्र नमस्कारं कुर्वन्ति। ज्येष्ठानां कृते प्रणामं कुर्वन्ति, कनिष्ठानां कृते सादरं स्नेहभावम् आलिङ्गनं कुर्वन्ति। तर्हि आदौ एकवारं वदामि। अस्माकम् एतत् पर्व समाजे एका वार्ता प्रेषितं भवति। किं वार्ता? तस्य प्रयोजनं किमस्ति? सर्वे एकत्रित भूत्वा कार्याणि साधयन्ति, एकत्रित भूत्वा भोजनं कुर्वन्ति। प्रधानलक्ष्यं प्रयोजनं भवति। सर्वे शत्रुः भवति चेदपि मिलित्वा सर्वे कार्याणि साधयन्ति। तत् गौरवस्य विषयं वर्तते। तर्हि आदौ जानीमः किं? प्रथमे कदा परिपाल्यते? यदा कृषकः आनन्ददायकं भवति। यदा फलानि आगच्छन्ति, वृक्षे फलानि यदा आगच्छन्ति तस्मिन् समये, तदा अर्थात् भाद्रपदमासस्य पञ्चमी तिथौ, अर्थात् आङ्ग्रेजी मासस्य जुलै आगस्ट् मध्ये भवति नुआखाई पर्व। ततः अनन्तरं कृषिक्षेत्रे सर्वे कृषकाः, सर्वे जनाः कृषिक्षेत्रं प्रति गच्छन्ति, पूजार्चनां कुर्वन्ति। का देवी? अभीष्टदेवी मा सम्बलेश्वरी देवी पूजार्चनां कुर्वन्ति। ततः परं सर्वे मिलित्वा रसयुक्तं नवान् अन्नं भोजनं सर्वे खादन्ति, आनन्देन खादन्ति। नव्यपत्रे नूतनपत्राणि स्वीकृत्य निर्माणं कृत्वा, पात्राणि निर्माणं कृत्वा सर्वे भोजनं कुर्वन्ति। ततः परं सर्वे पूर्णरूपेण कनिष्ठानां कृते, बालकानां कृते सस्नेहभावः प्रदर्शयन्ति, ज्येष्ठानां कृते प्रणामं कुर्वन्ति, आलिङ्गनं कुर्वन्ति सर्वे। इति भावः वर्तते।